अथ एकसप्ततितमोऽध्यायः। अनुराधा नक्षत्रम् चतुर्थचरणम्। शिव उवाच बन्दीजनो वसत्येकः सौराष्ट्रविषये शुभे स कविर्भाग्यवान् देवी स्वकर्मनिरतः सदा तस्य स्त्री सुन्दरी देवी पतिसेवासु तत्परा एकस्मिन् दिवसे देवी ब्रह्मचारी समागतः आतिथ्यकरणे तस्य चासमर्थस्तदा शिवे उपोषणं कृतं तेन द्वारे बन्दिजनस्य च प्रभाते सवरारोहे शापं दत्त्वा गतस्तु वै ततस्तु दैवयोगेन मार्जारी तत्र सूतिका पञ्चपुत्राः वरारोहे गातिता तेन भामिनी मार्जारी च तदा देवी क्षुधार्ता च तदा तथा ततो बहुतिथे काले तस्य मृत्युरभूत् पुरा पत्नी पतिव्रता तस्य सती जाता च तत्क्षणात् सत्यलोके वरारोहे युगमेकम् उवास सः पत्न्या सह वरारोहे सौख्यं हि मनसेप्सितम् भुक्तं देवाङ्गना सार्धं पुनः पुण्यक्षये सति मानुषत्वं ततो लेभे सह पत्न्या वरानने धनधान्यसमायुक्तो वरा भार्या विवाहिता पुत्रश्चापहवो जाताः तेषां मृत्युरभूत् किल सा ज्वरेण समुद्विग्ना मध्ये तापयुता पुनः तस्य पापस्य वै शान्तिं शृणु त्वं गिरिजेवरे जातवेदस्य मन्त्रेण लक्षजाप्यं चकारये बिडालप्रतिमां कृत्वा पञ्चबालेन संयुता स्वर्णरोप्यस्य वा देवी फलपञ्चदशस्य तु सवस्त्रां वै तदा दद्यात् ब्राह्मणाय वराणनि गामेकां रक्तवर्णां च तां विप्राय प्रदापयेत् अमायां पिण्डदानं च सोमवासरे तथा गुरौ व्रतं च रविसप्तम्यां क्रियते भार्यया सह ततः पुत्रो भवेत् देवी चिरञ्जीवी तथोत्तमः व्याधिनाशो भवेत् देवी वन्द्यात्वं च प्रशाम्यति इति एकसप्ततितमोऽध्यायः।